अवतु माम् अवतु भक्तारम्। ओम शांति शांति शांतिः। ओम शन्नो मित्रश्च वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीद तद्भक्तारमावीद आवीत् माम् आवीत् भक्तारम्। ओम शांति शांति शांतिः। अस्यां शुभदिवसे यजमानस्य कलिगोलगोत्रोद्भवस्य सहानारेड्डी नामधेयस्य मुक्तमल्लानाम्न्याः सह कुटुम्बानां क्षेमारोग्यदा सिद्ध्यर्थं श्री लक्ष्मी नरसिंहस्वामिनः अनुग्रहदा सिद्ध्यर्थम् अद्य विशेषतः स्वाति नक्षत्र प्रयुक्त नवकलशस्नानं करिष्ये। ओम भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुभागुञ्जस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांतिः। ओम नमो वाचे याचोदिताय चानुदिता तस्मै वाचे नमो नमो वाचे नमो वाचस्पतये नमः। ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामारुषयो मन्त्रकृतो मन्त्रपदयः परागुरुमामृषीं मन्त्रकृत पूर्यश्च शर्म ब्रह्म प्रजापतिं। भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्करणमुपस्करणमुपस्करणं मे प्रजाली पशूनां भोजासमुपस्करणमहं प्रजाली पशूनां भोजासं प्राणापानोर्मृत्योर्मापादं प्राणापानोर्मापादिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यादशुश्रूषेण्यां मनुष्येभ्यस्तन्मा देवा अवन्तु शोभानि पितरो न वदन्तु। ओम शांति शांति शांतिः। ओम तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ओम शांति शांति शांतिः। ओम अथ पुरुषो हवै नारायणो कामयत प्रजा सृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात्